नवमः सर्गः अन्तःपुरवर्णनम्। तस्यालयवरिष्ठस्य मध्ये विपुलमायतं ददर्श भवनश्रेष्ठं हनुमान् मारुतात्मजः। अर्धयोजनविस्तीर्णम् आयतं योजनं हि तत् भवनं राक्षसेन्द्रस्य बहुप्रासादसङ्कुलम्। मार्गमाणस्तु वैदेहीं सीतामायतलोचनां सर्वतः परिचक्राम हनुमान् हरिसूदनः। उत्तमं राक्षसावासं हनुमानवलोकयन् आससादात लक्ष्मीवान् राक्षसेन्द्र निवेशनम्। चतुर्विशाणैर्द्वीर् अदैस्त्रिविशाणैस्तथैव च परीक्षिप्तमसम्बाधं रक्ष्यमाणमुदायुधैः। राक्षसीभिश्च पत्नीभिः रावणस्य निवेशनम् आहृताभिश्च विक्रम्य राजकन्याभिरावृतम्। तन्नक्रमकराकीर्णं तिमिङ्गिलजशाकुलं वायुवेगसमाधूतं पन्नगैरिव सागरम्। या हि वैश्रवणे लक्ष्मीर्या चेन्द्रे हरिवाहने सा रावणगृहे सर्वा नित्यमेव नपायिनी। या च राज्ञ कुबेरस्य यमस्य वरुणस्य च तादृशी तद्विशिष्टा वा रुद्धि रक्षो गृहेष्विह। तस्य हर्म्यस्य मध्यस्थं वेश्म चान्यत् सुनिर्मितं बहूनिर्व्यूहसङ्कीर्णं ददर्श पवनात्मजः। ब्रह्मणोऽर्थे कृतं दिव्यं दिव्यद्विश्वकर्मणा विमानं पुष्पकं नाम सर्वरत्नविभूषितं। वरेण तपसा लेभे यत्कुबेरः पितामहात् कुबेरमूर्जसा जित्वा लेभे तद्राक्षसेश्वरः। इहा मृगसमायुक्तैः कार्तस्वरविभूषितैः सुकृतैराचितं तम्बैः प्रदीप्तम् इव च श्रिया। मेरुमन्दरसङ्काशे आलिकद्भिरिवाम्बरम् कूटागारे शुभाकारैः सर्वतः समलङ्कृतम्। ज्वलनार्कप्रतीकाशं सुकृतं विश्वकर्मणा हेमसोपानसंयुक्तं चारु प्रवरवेदिकं जालवातायनैर्युक्तं काञ्चनैः स्फाटिकैरपि इन्द्रनीलमहानीलमणिप्रवरवेदिकम्। विद्रुमेण विचित्रेण मणिभिश्च महादनैः निस्तुलाभिश्च मुक्ताभिस्तलेनाभिविराजितम्। चन्दनेन च रक्तेन तपनीय निभेन च सुपुण्यगन्धिना युक्तं तरुणादित्य सन्निभम्। कूटागारैर्वराकारैर्विविधैः समलङ्कृतं विमानं पुष्पकं दिव्यम् आरुरोह महाकविः। तत्रस्थः स तदा गन्धं पानभक्ष्यान्न सम्भवं दिव्यं सम्मोषितं जिग्रद्रूपवन्तं निवानिलम्। सगन्धस्थं महासत्त्वं बन्धुर्बन्धुं निवोत्तमम् इत ये हीत्युवाचेव तत्र यत्र स रावणः। तदस्तां प्रस्थितशालां ददर्श महतीं शुभां रावणस्य मनः कान्तां कान्तामिव वरस्त्रियम्। मणिसोपानविकृतां हेमजालविराजितां स्फाटिकैरावृततलां दन्तान्तरितरूपिकाम्। मुक्ताभिश्च प्रवालैश्च रूप्य चामीकरैरपि विभूषितां मणिस्तम्भैः सुबहुस्तम्भभूषिताम्। समैरुजुभैरत्युच्चैः समन्तात् सुविभूषितैः स्तम्भैः पक्षैरिवात्युच्चैर्दिवं सम्प्रस्तुतामिव। महत्या कुतयास्तीर्णां पृथ्वीलक्षणाङ्कयो पृथ्वीमिव विस्तीर्णां स राष्ट्रगृहमालिनीं नादितां मत्तविहगैर्दिव्यगन्धादिवासितां पराद्यास्तरणोपेतां रक्षोधिपनिषेवितां। धूम्रमगरुधूपेन विमलां हंसपाण्डुरां चित्रां पुष्पोपहारेण कल्मा क्षीमिव सुप्रभां मनसंह्लादजननीं वर्णस्यापि प्रसादिनीं तां शोकनाशिनीं दिव्यांशय सञ्जननीमिव। इन्द्रियाणीन्द्रियार्थैश्च पञ्च पञ्चभिरुत्तमैः तत्प्रयामास मातेव तदा रावणपालिता। स्वर्गोऽयं देवलोकोऽयम् इन्द्रस्येयं पुरी भवेत् गान्धर्वीयं पुरीः
सादित्यमन्यत मारुतिः प्रध्यायत इवापश्यत् प्रदीपांस्तत्र काञ्चनान् दूतानिव महादूतैर्देवे देवनेन पराजितान् दीपानां च प्रकाशेन तेजसा रावणस्य च अर्चिभिर्भूषणानां च प्रदीप्तेत्यभ्यमन्यत ततोऽपश्यत् कुतासीनं नानावर्णाम्बरस्रजम् सहस्रं वरनारीणां नानावेशविभूषितम् परिवृत्तेऽर्धरात्रे तु बाणनिद्रावशं गतम् क्रीडित्वोपरतं रात्रौ सुष्वापबलवत्तदा तत्र सुप्तं विरुरुचे निःशब्दान्तरभूषणम् निःशब्दहंस भ्रमरं यथा पद्मवनं महत् तासां संवृतदन्तानि मीलिताक्षाणि मारुतिः अपश्यत् पद्मगन्धीनि वदनानि सुयोषिताम् प्रबुद्धानीव पद्मानि तासां भूत्वा क्षपाक्षये पुनः संवृतपत्राणि रात्राविव बभूस्तदा इमानि मुखपद्मानि नियतं मत्तषट्पदाः अम्बुजानीव फुल्लानि प्रार्थयन्ति पुनः पुनः इति चामन्यत श्रीमानुपपत्तया महाकविः मेने हि गुणतस्तानि समानि सलिलोद्भवैः सारस्य शिशुभे शालाताभिः स्त्रीभिर्विराजिता शारदीव प्रसन्ना द्यौ ताराभिरभिशोभिता स च ताभिः परिवृतः शुशुभे राक्षसादिभः यथा ह्युरुपतिः श्रीमान् ताराभिरभिसंवृतः यश्यवन्ते अम्बरा ताराः पुण्यशेषसमावृताः निमास्ताः सङ्गताः कृत्स्ना इति मेने हरेस्तदा ताराणामिव सुव्यक्तं महतीनां सुभार्चिषां प्रभावर्णप्रसादाश्च विरेजुस्तत्र योषितां व्यावृत्तगुरुपीनस्रक्प्रकीर्णवरभूषणाः पानव्यायामकालेषु निद्रापकृतचेतसः व्यावृत्ततिलकाः काचिदुद्भ्रान्तनूपुराः पार्श्वे दलितहाराश्च काचित् परमयोषितः उक्ताहारवृताश्चान्याः कश्चिद्विश्रस्तवाससः व्यावृत्तरशनादामाः किशोर्या इव वाहिताः सुकुण्डलधराश्चान्या विच्छिन्नं मृदितस्रजः गजेन्द्रमृदिताः फुल्ला लता इव महावने चन्द्रां शुकिरणाभाश्च हाराः कासाञ्चिदुत्कटाः हंसा इव बभुः सुप्ताः स्तनमध्येषु योषिताम् अपरासां च वैडूर्याः कादम्बा इव पक्षिणः हेमसूत्राणि चान्यासां चक्रवाका इव भवन् हंसकारण्डवाकीनाश्चक्रवाकोऽपि शोभिताः आपगा इवता रेजो जगनैः पुलिनैरिव किङ्किणी जालसङ्काशास्तावक्त्र कनकाम्बुजाः भावग्राहाय शस्तीराः दत्ता नद्या इव बभुः मृदुष्वङ्गेषु कासां चित्तकुचाग्रेषु च संस्थिताः बभूवुर्भूषणानीव शुभाभूषणराजयः अंशुकान्ताश्च कासाञ्चिन्मुखमारुतकम्पिताः उपर्युपरि वक्त्राणां व्याधूयन्ते पुनः पुनः ताः पताकाः इवोद्भूताः पत्नीनां रुचिरप्रभाः नानावर्णाः सुवर्णानां वक्त्रमूलेषु रेजिरे ववर्गुश्चात्र कासाञ्चित् कुण्डलानि शोभार्चिषां मुखमार्तसंसर्गान् मन्दं मन्दं सुयोषिताम् शर्करासवगन्धैश्च प्रकृत्या सुरभिः सुखः तासां वदननिःश्वासशिशेवे रावणं तदा रावणाननशङ्काश्च काचिद्रावणयोषितः मुखानि च सपत्नीनाम् उपाजिग्रन् पुनः पुनः अत्यर्थं सक्तमनसो रावणेतावरस्त्रियः अश्वतन्त्राः सपत्नीनां त्वमेवाचरं सदा बाहूनुपनिदायान्याः पारिहार्यविभूषितान् अंशुकानि च रम्यानि प्रमदास्तत्र शिष्यरे
अन्या वक्षसि चान्यस्यास्तस्याः काश्चित् पुनर्भुजम् अपरा त्वं मन्यस्यास्तस्याश्चाप्यपरा भुजौ उरूपाश्वकटि पृष्ठम् अन्योन्यस्य समाश्रिताः परस्परनिविष्टाङ्ग्यो मदस्नेहवशानुगाः अन्योन्यस्याङ्गसंस्पर्शात् प्रीयमाणाः सुमध्यमाः एकीकृतभुजाः सर्वाः सुषुपुस्तत्र योषितः अन्योन्य भुजसूत्रेण स्त्रीमाला ग्रथिता हि सा मालेव ग्रथिता सूत्रे शुशुभे मत्तः षट्पदा गतानां माधवे मासि फुल्लानां वायुसेवनात् अन्योन्यमाला ग्रथितं संसक्त कुसुमोच्चयम् व्यतिवेशित सुस्कन्धम् अन्योन्य भ्रमराकुलम् आसीद्वनमिवोद्धूतं स्त्रीवनं रावणस्य तत् उचितेष्वपि सुव्यक्तं न तासां योषितां तदा विवेकशक्यादातुं भूषणाङ्गाम्बरस्रजां रावणे सुखसंदृष्टे ताः स्त्रियो विविधप्रभाः ज्वलन्तः काञ्चना दीपाः प्रैक्षन्ता निमिषा इव राजर्षि पितृदैत्यानां गन्धर्वाणां च योषितः राक्षसान् चाभवन् कन्यास्तस्य कामवशं गताः युद्धकामेन ताः सर्वा रावणेन कृता स्त्रियः समदामदनेनैव मोहिताः काचिदागताः न तत्र काश्चित् प्रमदाः प्रसह्य वीर्योपपन्नेन गुणेन लब्धाः न चान्यकामापि न चान्यपूर्वाः विना वरार्हां जनकात्मजां तां न चाकुलीना च न हीनरूपा न दक्षिणा नानुपचारयुक्ता भार्या अभवत्तस्य न हीनसत्त्वा न चापि कान्तस्य न कामनीया बभूव बुद्धिस्तु हरीश्वरस्य यदि दृशि राघवधर्मपत्नी इमा यथा राक्षसराजभार्याः सुजातमस्येति साधु बुद्धेः पुनश्च सोऽचिन्तयदातरूपो ध्रुवं विशिष्टा गुणतो हि सीता अथायमस्यां कृतवान् महात्मा लङ्केश्वर कष्टमनार्यकर्म इति श्रीमद् रामायणे सुन्दरकाण्डे 9मः सर्गः।